नमस्सभायै। अद्य चवैतुहि इत्यस्य पक्षतः एकं कविसम्मेलनम् आयोज्यते। तस्य च नाम वर्तते का विद्या कवितां विना इति। अत्र कवीनां समवायः अस्ति इति कारणात् प्रथमम् अहं स्वरचितेन एकेन पद्येन मङ्गलाचरणं कृत्वा अनन्तरं कवीनां परिचयं कारयिष्यामि। पीयूषतुल्यवचसं मृदुसुन्दरास्यं देवोडुवृन्दहिमरश्मिमुदारचित्तं रामं विदेहतनया हृदयेश्वरन्तं कोदण्डपाणिमरिमर्दनमानतोऽस्मि। आम्, पुनः नमांसि सर्वेभ्यः। अधुना सर्वेषां कवीनां परिचयः मया दास्यते। तर्हि अद्य अस्माकं सन्निधौ 4 कवयः समागताः सन्ति। ते च सर्वे युवानः अपि सन्ति। तर्हि तेषु प्रथमः अस्ति सूर्यहेब्बार महोदयः, कर्णाटकराज्यात् अस्ति। पुनः आलङ्कारिकः अस्ति, तथा सः अधुना विकिपीडिया इत्यस्य संस्कृत विकि इत्यत्र संस्कृतकार्यं कुरुते। तर्हि तस्य स्वागतं प्रथमम् अहं करोमि। पुनः गोविंद पौडेल महोदयाः अस्माकं समक्षे सन्ति। ते मूलतः नेपालदेशीयाः, अधुना वाराणस्यां सन्ति। अधीतव्याकरणाः, व्याकरणशास्त्रे पारङ्गताः, पुनश्च अन्यानि शास्त्राणि अपि अधीयानाः सन्ति। अधुना शास्त्रार्थसभासु एते बहुधा द्रष्टुं शक्याः। एतेषामपि अहं स्वागतं विदधामि। पुनः अस्माकं सुकवयित्री अस्ति योगिता छत्रे। एषा अपि मूलतः वैयाकरणा अस्ति, पुनः गोवा प्रदेशे निवसति। शृङ्गगिरौ अध्ययनं कृतवती व्याकरणशास्त्रस्य। अधुना एषा ई-गङ्गोत्री ट्रस्ट् इत्यत्र संस्कृतकार्यं करोति। एतस्याः महोदयायाः अपि स्वागतं। पुनः अभिषेक उपाध्यायवर्यः अस्माभिः सह वर्तते। सोऽपि आलङ्कारिकः वर्तते। राष्ट्रस्तरीयस्पर्धासु बहुवारं लब्धपदकोऽपि अस्ति। पुनः अधुना राष्ट्रीयसंस्कृतसंस्थानस्य जयपुरपरिसरे शोधकार्यं करोति साहित्यविषये। तस्यापि स्वागतं। तर्हि अद्य अस्माभिः कविसम्मेलने दत्तपदी इति स्पर्धा आयोजिता वर्तते। तत्र दत्तपद्याः परिचयः सूर्यहेब्बार महोदयेन दीयते। अष्टावधानेषु एकम् अङ्गं वर्तते दत्तपदी इति। सूर्यहेब्बार महोदयाः 12 वारं तैः अष्टावधानं कृतं महोदयैः पूर्वं। पुनः तत्र प्रष्टृरूपेणापि आसन्। तस्मात् तान् अनुरुन्धे यत् दत्तपद्यस्य विषये किञ्चित् अस्मान् बोधयतु इति। सर्वेभ्यः नमस्काराः। अत्र दत्तपदी इति विषये किञ्चित् वक्तव्यम् अस्ति। का नाम दत्तपदी इति? पद्यम् इत्युक्ते सर्वे जानन्ति एव। तत्र 4 पादाः भवन्ति। तदनुसृत्य अत्र 4 शब्दाः उच्यन्ते। दत्तपदी पृच्छकेन यः दत्तपदीं पृच्छति सः आदौ 4 शब्दान् वदति। ते 4 शब्दाः कीदृशाः इत्युक्ते अन्यभाषीयाः वा स्युः, अर्थरहिताः वा स्युः, अथवा अनुचितार्थकाः वा स्युः। एकः विषयश्च दीयते, यतोहि पद्यरचनार्थं विषयः आवश्यकः। एवम् एकः विषयः 4 पदानि च पृच्छकेन दीयन्ते। यः पद्यं रचयति सः छन्दोबद्धे पद्ये प्रतिपादम् एकैकं पदं योजयित्वा तस्य पूरणं कुर्यात्, पद्यस्य पूरणं कुर्यात्। 4 पदानि तेन दत्तानि अपि उक्तानि स्युः, विषयः अपि वर्णितः स्यात्। प्रायः अवधानकलायां दत्तपदी इत्येषः विभागः प्रसिद्धः अस्ति। अहमत्र उदाहरणं न वदामि, कारणम् अग्रे वयं तदेव पश्यामः इति कारणतः। दत्तपदी इति शब्दस्य विषये किञ्चित् अस्माभिः ज्ञातव्यमस्ति।
दत्तपदी इति प्रयोगस्य अपेक्षया दत्तपदम् इति प्रयोगः प्रशस्ततरः इति विदुषाम् अभिप्रायः। यतोहि दत्तं पदं दत्तपदम् इति भवति, परन्तु दत्तपदी इति प्रयोगः एव प्रचलितः अस्ति अवधानसभासु वा अन्यत्र वा। अतः दत्तपदी इति प्रयोगमपि एवं साधयितुं शक्नुमः, दत्तपदम् अस्ति अस्मिन् इति दत्तपदी इति। एतत् शतावधानिनः आर् गणेशवर्यस्य कन्नडदल्लि अवधानकले इत्यस्मिन् पुस्तके एषः अंशः विवृतः अस्ति। धन्यवादाः। आम्, धन्यवादाः सूर्यहेब्बार महोदयाय। तेन बहु सम्यक् व्याख्यातं यत् दत्तपदी नाम किमिति, का इति। तर्हि अस्माभिः तत्र समस्यात्रयं दत्तं वर्तते दत्तपदी इत्यत्र। तान् प्रथमं सर्वेभ्यः दर्शयामः। इयं प्रथमा समस्या वर्तते, हम शुद्ध गरीब हैं इति। हिंदी मीडियम इति हिंदी भाषा चलच्चित्रात् उद्धृतं वचनं वर्तते। पुनः शुद्धपदं तु संस्कृतं पदमेव। अन्यानि पदानि यथा महोदयेन उक्तानि तथा हिंदी भाषातः उद्धृतानि वर्तन्ते। अस्य विषयः वर्तते नगरम् इति। पुनः द्वितीया समस्या। द्वितीया समस्या वर्तते कभी खुशी कभी गम इति। इदं तु चलचित्रस्य एव नाम वर्तते, कभी खुशी कभी गम इति। अस्य विषयः वर्तते भयम् इति। पुनः तृतीया समस्या, रिस्क नहीं लेने का। हेरा फेरी अथवा फिर हेरा फेरी इति चलचित्रात् उद्धृतं वचनम् इदं वर्तते। अस्य विषयः वर्तते प्रेम इति। पुनः सामान्यतया विषयः अस्माभिः प्रदत्तः, किन्तु कवयः तस्मिन् विषये वा विषयान्तरे वा कर्तुं शक्नुवन्ति। तत् कवीनाम् इच्छा इत्यपि नियमः स्थापितः। तर्हि अस्मिन् विषये वा विषयान्तरे वा, नाम स्वाभीप्सिते विषये वा कवयः प्रस्तुतिं कुर्युः इति अत्र नियमः अस्ति। तत् ते स्वतन्त्राः सन्ति तद्विषये। तर्हि परिचयादिकम् अस्माभिः ज्ञातं दत्तपदी इत्यस्य विषये। अहं तर्हि कविषु प्रथमं गोविन्दपौडेलवर्यान् अनुरुन्धे यत् तैः या दत्तपदी पूरिता वर्तते तानत्र प्रस्तुतीकुर्वन्तु इति। स्वागतं गोविन्दवर्याणाम्। सर्वे अत्र आन्तर्जालिकसभामध्ये समुपस्थितेभ्यः सर्वेभ्योऽपि नमो वचनं व्याहरामि। विशिष्य मम कृते न श्रूयते वा, उच्यते वा तैः? हरि ओम्। अपि अहं श्रूये। ध्वनिराजाति वा इदानीं? आम् आं महोदय, आयाति। एवं। मम अयं प्रथमः अयम् अवसरः, प्रथमः अयं मदीयः प्रयत्नः। इदं प्राथम्येन अस्मिन् कर्मणि प्रेरितवत्यः अस्मान् मित्रमणिभ्यः विघ्नेशगणपाठिमहोदयेभ्यः अहं कृतज्ञताज्ञापनम् अप्रकटय्य अस्मिन् कर्मणि प्रवर्तितश्चेत्
प्रवृत्तस्य कृतघ्नतादोषः आपद्यते इति मन्ये। इदानीं प्रस्तुतप्रसङ्गम् अनुसरामः। हम शुद्ध गरीबः इति विषयम् अवलम्ब्य नगरम् इति तत्र शीर्षकमासीत्। तत् शीर्षकमादाय अयं पद्यमिदं विरचितं विद्यते। सर्वेप्यहो हमहमित्यतिलङ्घ्य सर्वान् विक्रीणते किमपि शुद्धपदार्थकं न। यः स्याद् गरी बलवतापि कथं नु भोज्यो अतः भोज्यो तो है सखे पुरवरं झटिति त्यजत्वम्। वस्तुतः पुरवर इति संज्ञा दीयते। पुरीषु वा यः श्रेष्ठः यत् श्रेष्ठं नगरम् इति। परन्तु वस्तुतः तत्र श्रेष्ठं न भवति इति किञ्चित् इतः ध्वनयितुम् अभीष्टम्। प्रायः अर्थः सरलः एव वर्तते। सर्वेपि अहो अहमहम् इति अतिलङ्घ्य सर्वान्, अहमेव प्रथमतया सर्वानपि विजित्य धनी भूयाम् इति कृत्वा भूयाशम् इति कृत्वा सर्वेपि सोत्साहं व्यापारे प्रवर्तन्ते। विक्रीणते किमपि शुद्धपदार्थकं न। कश्चिदपि शुद्धः पदार्थः आपणे न मिलति। यः स्याद् गरी, यः पदार्थः गरी, अत्र दत्तपदानुरोधेन गरः अस्यास्ति इति गरी, गरः विषं। यः गरी पदार्थः सः बलवतापि कथं नु भोज्यः। बलवानपि जनः गर विषमिश्रितं पदार्थं सोऽपि कथं भुञ्जीयात्। अतः बलवतापि नगरं त्याज्यम् इति अत्र अभिप्रेतम्। अतः है सखे, है इति अव्ययं, पुरवरं झटिति त्यजत्वं। त्वं यदि आत्मनः श्रेयः वाञ्छसि चेत् त्वं पुरवरं झटिति त्यज इति अस्य पद्यस्य अभिप्रायः। पद्यान्तरं पुनः हम शुद्ध गरीब हैं इति पदचतुष्टयं समादाय पद्यान्तरं विद्यते। योऽहं मन्यैः सुदुष्प्रापः सुगमः शुद्धचेतसां सत्सङ्गरी बली रामस्तं मुदा मनवामहै। अत्र प्रथमे पादे योऽहं मन्यैः सुदुष्प्रापः भगवतो रामचन्द्रस्य विषये अयं श्लोकः। यः रामः अहं मन्यैः, ये आत्मानं अहमप्यस्मि किञ्चित् इति मन्वते, तेषां कृते सुदुष्प्रापः, अत्यन्तं दुष्प्रापः। तथा शुद्धचेतसां सुगमः, येषां चित्तं शुद्धं तादृशाणां कृते यः सुगमः वर्तते। सत्सङ्गरी, सङ्गरः इत्यस्य युद्धमर्थः, प्रतिज्ञाचार्थः। यस्य प्रतिज्ञा सत्या वर्तते, यां प्रतिज्ञां करोति तां कथञ्चिदपि पालयत्येव। अतः सत्सङ्गरी, सत्यप्रतिज्ञः बली, बलवान् रामः यः भगवान् रामचन्द्रः, तं मुदा मनवामहे, तं रामभद्रं प्रसन्नतापूर्वकं मनवामहे, वयं मन्यामहे, वयं हृदि भावयामहे इति अस्य वृत्तस्य अर्थः। अत्र योऽहं मन्यैः सुदुष्प्रापः इत्यत्र हम् इति पदं योजितं। सुगमः शुद्धचेतसाम् इत्यत्र शुद्ध इति पदं योजितं। सत्सङ्गरीब इति गरीब इति पदम् अत्र मया न्यवेशि। तथैव तं मुदा मनवामहै इत्यत्र है इति पदमागतम् इति कृत्वा हम शुद्धगरीबः इति चत्वारि पदानि अत्र निविष्टानि। किञ्चित् निरूपितं। या काकभीत्या श्रयते कुटीरं, काकस्य पक्षिविशेषस्य भीत्या कुटीरं श्रयते, आश्रयते, कुटीरम् आश्रयते। तथा आकुसीतातपभीतिहेतोः, तत्र दत्तपदानुसारं वर्णनीयम् इति कृत्वा आकुभ्यः पुनः सीतातपादिभ्यश्च भीतिकारणात् या कुटीरम् आश्रयते। किंवत्नि या स्यात् सुखभीतिभीता,
यद्यपि श्रुतात् भयं न जायते, कस्यचिदपि भीतिर्न जायते प्रायः, तथापि अत्यन्तभीरुत्वं प्रतिपिपादेशया इदमुच्यते। किं वच्मि या स्यात् सुखभीतियुक्ता तस्या भवेत् कः सुगमोऽत्र पन्थाः। तादृशी यदि काचिद् वर्तते चेत्, तादृशो वा कश्चन वर्तते चेत् तस्य कृते कः पन्थाः सुगमो भवेत्। कश्चिदपि पन्थाः सुगमः अयम् इति पद्येनान्येन ध्वनयितुम् इष्टम्। पद्यान्तरं पुनः इदम् अनुष्टुप्वृत्ते लोकभीषणसामर्थ्यम् आकुशीर्ष्णासनाथितं शोकभीत्योः प्रहर्तारं त्यक्त्वा मा स्म गमः क्वचित् इति पद्यं वर्तते। अत्र भगवतः विघ्नेशस्य स्तुतिः। यः खलु विघ्नेशः गणेशः शोकभीषणसामर्थ्यं लोकभीषणसामर्थ्यं लोकान् भाययितुम् अत्यन्तं समर्थः, दुष्टलोकं भाययितुं समर्थः। पुनश्च आकुशीर्ष्णा सनाथितं, तस्य वाहनम् आकुः मूषकः इति प्रसिद्धः। वाहनः अस्ति इति कृत्वा सः सर्वदा नमति भगवन्तम्। अतः आकुशीर्ष्णा सनाथितं शोकभीत्योः प्रहर्तारम्। यद्यपि भीषणसमर्थः तथा भीत्यारकः, अत एव विघ्ननिवारणार्थम् आदौ स एव स्तूयते। अतः शोकभीत्योः प्रहर्तारं त्यक्त्वा, तादृशं गणेशं त्यक्त्वा मा स्म गमः क्वचित् क्वचित् मा गमः इति अस्य तात्पर्यम्। अत्रापि कभी खुशी कभी गम् इति प्रत्येकं पदानि प्रतिपदं निवेश्य इदं वृत्तबन्धनं कृतं वर्तते। एतदनन्तरं इदं तृतीयं वर्तते रिस्क नहि लेने का इति। अत्रापि अनुष्टुप्वृत्ते इदम् आरचितम्। अत्र समारूढ हरिस्कन्धान् अहीनामपि पीडकान् प्रदर्श्य मृदुले नेत्रे काचिदस्मान् वशे करोत् इति कस्याश्चन युवत्याः विषये इदं वृत्तम्। यद्यपि वयं समारूढ हरिस्कन्धाः, हरीणां सिंहानां स्कन्धेष्वपि वयम् आरूढवन्तः, तादृशाः वयं शूराः। अहीनामपि पीडकान् अहीन अपि वयं पीडयामः, तादृशान् अस्मान् प्रदर्श्य मृदुले नेत्रे, अत्यन्तं कोमले नेत्रे रुचिकरे नेत्रे प्रदर्श्य काचित् युवतिः अस्मान् वशे अकरोत् इति अस्य हार्दम्। अत्रापि रिस्क नहि लेने का इति चत्वारि पदानि यथापदं प्रयुज्य अत्र पुनः विरचितं द्वितीयं विद्यते। पद्यं विद्यते। हरिस्कन्धसमासीनां नहीदृगिति संस्तुतां रक्ताक्तचैलेनेषत् तां वृतां कालीमुपास्महे इति। भगवत्याः कालीदेव्याः विषये अयं श्लोकः। अत्रापि प्रतिपादं रिस्क नहि लेने का इति यथाक्रमं चत्वारि पदानि निवेशितानि सन्ति। प्रथमे पादे हरिस्कन्धसमासीनाम् इति पदं काल्याः विशेषणं। या खलु काली हरिः सिंहः, तस्याः स्कन्धे समासीना वर्तते, समारूढा वर्तते, सा काली हरिस्कन्धसमासीनां नहीदृगिति संस्तुताम्। अस्य अभिप्रायः सा काली इद्रिग् वर्तते इति संस्तुता नास्ति। अर्थात् तत्सदृश कालीसदृशं तद् अभ्यधिकं वा वस्तु किमपि नास्ति, अतः सा इत्थं वर्तते इति कृत्वा केनचित् उपमाप्रदर्शनं तस्याः कृते न कृतम्, अतः अनुपमेया इत्यर्थः। नहीदृगिति संस्तुताम्। यथा मुखादिकं वर्णयन्तः जनाः चन्द्रवत् मुखम् इति प्रतिपादयन्ति। तत्र चन्द्रमसः यत् श्रैष्ठ्यं वर्तते तद् मुखे आरोपयन्ति। कालीदेव्याः अभ्यधिकः कश्चित् नास्ति, यद्गतं श्रैष्ठ्यम् आदाय अत्र
कालीविषये पुनः उपमा क्रियेत। अतः ईदृक् इति या संस्तुता नास्ति सा अनुपमेया इत्यर्थः। न हि ईदृक् इति संस्तुताम् इदमपि काल्याः विशेषणं। रक्ताक्तचैले नेषत्तां वृतां तथैव युद्धं करोति सा युद्धभूमौ, अतः तस्याः चैलम् इत्युक्ते वस्त्रं रक्ताक्तं वर्तते, रक्तरञ्जितं वर्तते। अतः रक्ताक्तचैलेन ईषत् रक्ताक्तचैलेन वृतां तां कालीम् उपास्महे इति अस्य पद्यस्य अभिप्रायः। अत्र तु रिष्क नहि लेने का इति पदचतुष्टयं च निवेशितम् अत्र विद्यते। ईदृशी वर्तते खलु उपमी तादृशी काली नहि इति संस्तुताम् या रक्ताक्तचैकालीं आम् गोविन्दमहोदयैः अतीव सम्यक्तया स्वीयानि पद्यानि सार्थं प्रतिपादितानि। अधुना अहं योगिता महोदयाम् अनुरुन्धे सा स्वरचितानि पद्यानि प्रस्तूयतामिति। अनम्यूट करोतु। क्षम्यताम्, अधुना श्रूयते वा? हा। सर्वेभ्यः कविभ्यः तथा च आयोजकेभ्यः मम नमस्काराः। अत्र त्रयः विषयाः दत्ताः आसन्। तान् अनुसृत्य अहं पद्यत्रयं रचितवती अस्मि, तत्र प्रस्तोतुम् इच्छामि। सर्वप्रथमं नगरम् इति विषयः। सर्वे जानीमः, हम शुद्ध गरीब है इति चत्वारः शब्दाः आसन्। मया रथोद्धतायां प्रयत्नः कृतः अस्ति। पद्येषु यदि दोषाः स्युः तर्हि ज्येष्ठैः मर्षणीयाः। येह मन्दिरगता प्रभा शुभा या विशुद्धसलिला सरिद्भवा नागरी बहुविलक्षणा नवा हैमवर्णभवनेषु राजते इति पद्यम्। अत्र नागरी प्रभा इति अन्वयः। नगरे विद्यमाना या प्रभा अस्ति, क्षम्यताम्, तस्याः विषये उच्यमानमस्ति। नागरी प्रभा सा च कथमस्ति? शुभा वर्तते, मन्दिरगता वर्तते, किंच नगरे विद्यमानाः याः नद्यः सन्ति, सरितः, तासु वर्तमानं यत् जलं तेन पूर्णा सा प्रभा, नाम सरिद्भवा विशुद्धसलिला नागरी प्रभा। अनन्तरं कथमस्ति सा इति चेत् बहुविलक्षणा नवा च वर्तते, किंच नगरे विद्यमानानि यानि भवनानि सन्ति तानि च हैमवर्णयुतानि सन्ति। वस्तुतः हैमः इत्युक्ते एव वर्णः, पुनः वर्णशब्दस्य उपयोगः न करणीयः, तथापि मया कृतः अस्ति अत्र। हैमवर्णभवनेषु इति पदे यदि दोषाय स्युः तर्हि ज्येष्ठाः वदेयुः। हैमवर्णभवनेषु एषा प्रभा राजते
इति अन्वयः। अत्र येह मन्दिर इत्यत्र हम् इति पदम् आगतं। शुद्धपदानयने तु क्लेशः तावन्नासीत्। या च विशुद्धसलिला इति पूर्वं कृतवती आसं, किन्तु अस्माकं चवैतुः गणः एव अस्ति इति कृत्वा चकारादीनाम् उपयोगः न करणीयः इति मत्वा विशुद्ध इति कृतवती। तदनन्तरं मम वस्तुतः एतदेव आसीत्, अन्येपि कवयः गरीब इति शब्दं कथम् आनयन्ति इति तद्विषये। तर्हि प्रथमः कविः महोदयः यः वर्तते तेन बहु सम्यक्तया एव आनीतं। मया तु बहु शब्दं विहाय अन्यत् कथम् आनेतव्यम् इति चिन्त्यमानमासीत्। हि नागरी बहु इत्यत्र गरीब इति आगतम्। अनन्तरं हैम इत्यत्र है इति पदम् आगतमस्ति। तदनन्तरं भयम् इति शब्दः आसीत्, भयम् इति विषयः आसीत्। कभी खुशी कभी गम, कभी खुशी कभी भयम् इतिवत् आसीत् तद्। तर्हि अनुष्टुपि कृतमस्ति। लोकभीतिर्महाभीतिराखु शीघ्रगतिर्यथा शोकभीतिश्च सर्वेषां गमनस्य निरोधिनी इति कृतवती। अत्र वस्तुतः खुशी इति पदस्य आनयने मम कष्टम् अभवत्, यतोहि खुकारः अन्ते यत्र वर्तते तादृशः शब्दः आखु इति शब्दं विहाय अन्यः कोऽपि अस्ति वा इति न जानामि अहम्। अन्येपि यद् अत्र प्रस्तुवन्ति तेन ज्ञातुं शक्नुमः प्रायः अग्रे। तर्हि अत्र समासस्य आनयने अपि किञ्चित् कष्टम् अभवत्। सम्यक् अस्ति वा इति भवन्तः एव प्रमाणम्। लोकभीतिः कथमस्ति इति चेत् महाभीतिः, लोकात् प्राप्ता या भीतिः सा महाभीतिः च। आखु शीघ्रगतिर्यथा इत्यत्र शीघ्राजासौ गतिश्च शीघ्रगतिः, अनन्तरम् आखोः शीघ्रगतिः आखु शीघ्रगतिः इति कृतवती। भीतिः यथा आखु शीघ्रगतिः भवति तद्वत् भवति इत्युक्ते तस्याः गतिः बहु अधिका भवति इति विवक्षितम्। तदनन्तरं शोकभीतिः, शोकात् प्राप्ता च या भीतिः भवति इत्युक्ते दुःखवशात् या भीतिः आयाति सा भीतिः सर्वेषां गमनस्य निरोधिनी भवति, सर्वेषाम् अग्रे गमनं निरुणद्धि इत्यर्थः। तर्हि अत्र कभी खुशी कभी गम इति पदानि आनेतुं प्रयत्नः कृतः। अग्रे प्रेम इति विषयः अस्ति। तत्र शार्दूलविक्रीडिते प्रयासः कृतः मया। रिस्क नहीं लेने का इति पदानि। अत्र रिस्क शब्दस्य आनयने मम बहु रिस्क अभवत्, यतोहि अग्रे ककारः अस्ति इति कृत्वा यदि पदद्वयं स्यात् तर्हि जिह्वामूलीयं भवति। एकमेव पदं चेत् तर्हि षकारः भवति इति कृत्वा समस्या आसीत्। अतः मया रिष्क् इति पदं स्वीकृतं, षकारः एव योजितः अस्ति। प्रेम इत्यस्य विशिष्टं प्रेम अत्र स्वीकृतमस्ति, तच्च राष्ट्रप्रेम। राष्ट्रप्रेम परिष्करोति मनुजं पुण्यास्पदं मुक्तिदं, राष्ट्रेणैव न हीनतां गत इह प्राज्ञं बलं कर्हिचित्, बालेनेन्दुहठो यथा परिजने श्वास्थाप्यते प्रीतितः, तद्वत् राष्ट्रहितार्थकार्यकरणे गाम्भीर्यवन्तो जनाः इति पद्यम्। राष्ट्रप्रेम यद्भवति तत् कथमस्ति इति चेत् पुण्यास्पदं मुक्तिदं च अस्ति। तत् मनुजं परिष्करोति। राष्ट्रेणैव प्राज्ञं बलं, प्रज्ञावतां यद् बलं तत् न हीनतां गतं, गतमिह इति अत्र आवश्यकमासीत्। मम लेखने दोषः अस्ति। न हीनतां गतमिह प्राज्ञं बलं कर्हिचित्। प्राज्ञं बलं राष्ट्रेणैव हीनतां न गतम्। अनन्तरं यथा बालेन इन्दुहठः परिजनेषु आस्थाप्यते प्रीतितः।
उक्ते बालाः चन्द्रः आवश्यकः, इन्दुः आवश्यकः इति हठं कुर्वन्ति। ते तस्मिन् विषये बहु आग्रहवन्तः भवन्ति। यथा रामस्य उदाहरणं वयं जानीमः। रामः यदा लघु आसीत् तदा चन्द्रः आवश्यकः इति बहु आग्रहवान् आसीत्। सः प्रीतितः तथा आग्रहवान् आसीत्। तद्वदेव राष्ट्रहितार्थकार्यकरणे जनाः गाम्भीर्यवन्तः सन्ति। यथा बालः इन्दुप्राप्तौ गाम्भीर्यवान् भवति, तद्वत् जनाः राष्ट्रहितार्थकार्यकरणे गाम्भीर्यवन्तः सन्ति। किमर्थम् इति चेत् तेषां राष्ट्रप्रेम तत्र वर्तते इति। एवञ्च रिस्क् इत्यस्य स्थाने रिष्क् इति आगतं। न हि लेने का इति 4 पदानि अत्र आनेतुं मया प्रयासः कृतः। दोषाः कृपया मर्शनीयाः। सर्वेभ्यः धन्यवादाः। धन्यवादाः योगिता महोदयायै। तयापि बहु मनोमोदकानि पद्यानि अत्र प्रतिपादितानि। पुनः धन्यवादाः तस्यै। अधुना अहम् अभिषेकमहोदयं प्रार्थये यत् सः स्वीयानि पद्यानि अत्र प्रस्तुयेत् इति। स्वागतम् अभिषेकमहोदय। अन्म्यूट् करोतु। धन्यवादः विघ्नेशः। सरस्वत्यास्तत्त्वं कविसहृदयाख्यं विजयते। संयोजकं सर्वेभ्यः परिषदि उपस्थेभ्यः जनेभ्यः प्रणामान् निवेदयामि। ततश्च पद्यपञ्चकमेकम् अत्र प्रस्तोतुमिच्छामि। यथोक्तं योगितया यत् अत्र अस्मिन् उपक्रमे पदानाम् अन्वेषणे महत् काठिन्यं मया तु अन्वभूयत। अन्ये तु प्रायः शाब्दिकाः तथा शाब्दिकानां कार्पण्यं न भवति शब्दान्वेषणे, परं मया तु भृशं काठिन्यम् अन्वभूयत। इतोपि श्रावणीयमपि प्रत्यक्षम् अस्य उपक्रमस्य बहुधा नास्ति मम, अतः तत् काठिन्यमस्ति। यद्यपि संयोजकेन विषयाः प्रदत्ताः मह्यं तत्र रचनायै, परं तथापि अपारे काव्यसंसारे कविरेकः प्रजापतिरिति वचः मनसि कृत्य किञ्चित् मानसीयमपि विषयमादाय पद्यानि मया अत्र रचितानि। तत् अत्र उपस्थापयामि। प्रथमं यत् पद्यमस्ति तत् पद्यं यावत् काठिन्यम् अत्र अजायत तत् काठिन्यमादाय एव प्रस्तूयते साक्षात्। हम शुद्ध गरीब हैं इति दत्तपदीं विचार्य अहमपि वितनोमि प्रत्ययं शाब्दिकं अवितथमुपदेशं शुद्धतायै शृणोमि। अपि अहं सम्यक् श्रूये वा सर्वैः? आम्। अस्तु। अहमपि वितनोमि प्रत्ययं शाब्दिकं नु अवितथमुपदेशं शुद्धतायै शृणोमि। कविगुणवशिता गीर्नागरी बालिकेव तदपि न कुशलीहा दत्तपद्यां सखे हैः। हे सखे, मया किञ्चित् सर्वमधीतं, काव्यशास्त्रीयमपि तत्त्वं मया किञ्चित् अधिगतम्, अपि च शाब्दिकमपि ज्ञानं मयि किञ्चिदस्ति। शब्दानां शुद्धतायै साधुत्वाय अहं गुरुमुखात् अवितथं सत्यम् उपदेशं भृशं शृणोमि इति सर्वम् उपरितः व्याख्यायते। अहमपि वितनोमि प्रत्ययं शाब्दिकं नु। अहमपि यथा अन्ये कवयः शाब्दिकं प्रत्ययं ज्ञानम् अर्जयन्ति, तथा अहमपि शाब्दिकं ज्ञानं, शब्दशास्त्रीयं ज्ञानं किञ्चित् स्वीकरोमि। अपि च अवितथम् उपदेशं शुद्धतायै शृणोमि। शब्दानां शुद्धतायै, शब्दानां साधुत्वप्रतिपादनाय गुरूणाम् अवितथम् उपदेशं सत्यं वचः अपि शृणोमि। अपि च शाब्दिकमपि सौष्ठवं नास्ति। इतोपि कविगुणवसिता गीर्नागरी बालिकेव। कविगुणैः यथा नागरी बालिका, विदग्धा बालिका मया वशीकृता, मया वसिता। अत्र हास्यं किञ्चित् मया निक्षिप्तं वर्तते। कविगुणैः यथा
नागरी बालिका काचित् विदग्धा बाला काचित् मया वसिता तथैव गीः वागपि मया कविगुणैः वसिता। अतः अलङ्कारशास्त्रीयमपि ज्ञानं मयि किञ्चिदस्ति, परं तदपि न कुशलीः दत्तपद्यां सखे है। है सखे है इति संबोधन परम पदम अव्ययपदम। हे सखे अहं तदपि कारणबाहुल्ये सत्यपि कवित्वाय यानि कारणानि तेषां बाहुल्ये सत्यपि अहं दत्तपदीति उपक्रमे कुशली न भवामि। अत्र प्रथमपङ्क्त्याम् अहं, द्वितीयपङ्क्त्यां शुद्ध, तृतीयपङ्क्त्यां च गरीब, अपि च अन्तिमायां पङ्क्तौ है इति पदानि मया प्रयुक्तानि। पद्यान्तरम् पद्यान्तरं कृपया। अस्तु, इतोपि अधिकं गतम् एकम् अवश्यम्। अत्र यः विषयः प्रदत्तः तं विषयमादाय इदं पुरोदृश्यमानं पद्यं मया व्यलेखि। तत्र च अत्र मायायाम् इति लाक्षणिकं पदम्, अत्र मायापदेन मायानगर्यां लक्षणा वर्तते मायापदस्य इति। तत्र सुशांत सिंह राजपूत इत्यस्य कस्यचित् अभिनेतुः निधनं यज्जातं तन्निधनं समग्राय राष्ट्राय इदानीं दुःखकरम् अपि च अतीव आश्चर्यकरं वर्तते। तमेव वृत्तान्तमादाय पद्यविच्छित्तिः काचित् अत्र मया क्रियते। गतायां मायायां कलहमतिरादौ भवति नः। मायायां नाम मायानगर्यां गतायां सत्यां नः अस्माकं कलहमतिः आदौ जायते। वस्तुतः ये मुम्बै वास्तव्याः ते अत्र सुजनाः मुम्बै वास्तव्याः ते अत्र पद्यवचसा न गृह्यन्ते, अतः ते तथा न चिन्तयन्तु। तत्र ये प्रायः तथा जनाः ते एव अत्र पद्यवचसा गृह्यन्ते। अस्तु, गतायां मायायां कलहमतिरादौ भवति नः कियत् क्षुद्धं चेतो। कियत् शुद्धम् इत्येव शब्दः अस्ति, परं तत्र सन्धिवैशिष्ट्येन तत् विकारः तत्र दृश्यते। कियत् शुद्धं चेतो धनमदविलासेन हि विशाम् इयं मन्ये भ्रष्टा धिपतिनगरीव त्रिभुवने। काव्यशास्त्रीयः एकः नियमः, ये प्रायः काव्यं पठन्ति ते जानन्ति, ववयोरभेदः काव्यशास्त्रिभिः स्वीक्रियते, वयोरभेदः। अतः तत्र गरीब इत्येव पदमस्ति। यं मन्ये भ्रष्टा धिपतिनगरीव त्रिभुवने अतः है तस्यां वः कथमपि गतिर्नास्ति सुजनाः। अयि भो सुजनाः, वह युष्माकं गतिः कथमपि मायायां नाम मायानगर्यां नास्ति। यतोहि मायायां गतायां आदौ अस्माकं कलहमतिः भवति। सा च कलहमतिः किं रूपा भवति, यत् अत्र विषां जनानां, विशब्दः जनपरः पुरुषपरः, अत्र धनमदविलासेन, धनस्य यः मदः तस्य यः विलासः, तेन विलासेन जनानां चेतः कियत् शुद्धः, कियत् शुद्धमिति तत्र मतिः आदौ जायते। ततश्च कः निश्चयः भवति, यत् यथा काचित् भ्रष्टाधिपतिनगरी भवति, कस्याश्चित् नगर्याः अधिपतिः राजा भ्रष्टः भवति, सा या नगरी भवति तथैव त्रिभुवने इयं नगरी। तदेव पद्यम् अग्रे, तदेव नाम सा इयं नगरी पुरोदृश्यमाना नगरी भ्रष्टाधिपति नगरी इव मन्ये त्रिभुवने। अतः युष्मादृशानां सुजनानां गतिः तत्र मायायां नगर्यां नास्ति, अतः सा न उपादेया भवद्भिः। पद्यान्तरम् अस्तु, रिस्क नहीं लेने का
अस्तु संयोजकानां पद्यान्तरं वचः दर्शयतु गृहीतं मया कृपया। किमस्ति अस्तु संयोजकानां वचः मया वैपरीत्येन गृहीतं वस्तुतः अत्र दत्तपद्यां विषयः आसीत् प्रेम इति परं मया भयभावत्वेन इयम् अवसिता अतः तद् वैपरीत्येन पद्यानि लिखितानि अत्र भयम् अत्र विषयः अस्ति एकम् उद्यानमस्ति टाइगर रिजर्व एकमस्ति सरिस्का इति राजस्थानीयं किञ्चित् उद्यानं तत्र टाइगर रिजर्व अस्ति तत्र जनाः यथा हिंस्रपशून् द्रष्टुम् आगच्छन्ति तथैव तत्रत्यान् सर्पान् अपि जनाः द्रष्टुम् आगच्छन्ति इति कञ्चित् भावमादाय इति पद्यमत्र उपस्थाप्यते सरिस्कामण्डले रम्यान् अहिंश्च द्रष्टुमागताः अत्र प्रायः यावन्ति पद्यानि दत्तपद्याः सन्ति तानि तथा न कृतानि मुख्ये न कृतानि तथा मुख्यत्वेन न दृश्यन्ते तानि सरिस्कामण्डले रम्यान् अहिंश्च द्रष्टुमागताः व्यालानां कल्कलेनेह दृश्यन्ते कातरा जनाः तत्र सरिस्का मण्डले सरिस्का इत्यभिधेये उद्याने रम्यान् अहीन् रम्यान् सर्पान् द्रष्टुम् आगताः ये जनाः वस्तुतः ते सर्पान् द्रष्टुम् आगताः यतोहि सर्पाणां वैविध्यं तत्र दृश्यते अतः परं व्यालानां कश्चन कल्कल विशेषः शब्दः तत्र श्रूयते तैः अतः व्यालानामेव कल्कलेन इह अत्र सरिस्का मण्डले व्यालानां कल्कलेन शब्देन ते जनाः तत्र दृष्टुकामाः जनाः कातराः दृश्यन्ते भीरवः दृश्यन्ते इति कश्चन भावः अस्तु पद्यान्तरम् इदमपि पद्यं भयविषयम् एव लक्ष्यीकृत्य उल्लिखितं वर्तते कश्चित् राजा अस्ति यः महान् गुणशाली अस्ति महान् वीरः अस्ति सत्यामपि वीरतायां तस्य उत्साहः नास्ति योद्धुं उत्साहः अक्षीयत तस्य योद्धुम् अतः तस्य राज्ञः कविः राजानं योद्धुम् उपदिशति स च कथयति वैरीस्कन्धकृतप्रवाह शिवदो भीतेरपच्छेदकः सर्वैः प्रथमान्तैः पदैः राज्ञः गुणाः व्याख्यायन्ते कीर्त्यन्ते वैरीस्कन्धकृतप्रहार शिवदः भीतेरपच्छेदकः गाम्भीर्यादिगुणैः करोति विपुलं यो मानहीनं जगत् शत्रुश्रीनिचयेन कीर्तिममलां यः पुष्कले नेहते बाहुल्ये गुणसम्पदः भवति का भीतिर्हि या बाधते हे राजन् बाहुल्ये गुणसम्पदः बाहुल्ये भवति भवति इति क्षत्रिप्रत्यान्तं रूपं सप्तम्याः विभक्तेः बाहुल्ये भवत्यपि गुणसम्पदः गुणसमूहस्य बाहुल्ये सत्यपि का सा भीतिः या भवन्तं बाधते इति प्रश्नः सः इमं प्रश्नं सः कृतवान् कविः तत्र उपरितः राज्ञः गुणान् कथयति वैरीस्कन्धकृतप्रहारशिवदः भवान् वैरीस्कन्धकृतप्रहारः अस्ति वैरिणः स्कन्धयोः कृतः प्रहारः येन तादृशः भवान् महान् शूरः वर्तते अपि च जनेभ्यः प्रजाभ्यः शिवदः वर्तते कल्याणदायकः वर्तते भीतेः भयस्य साक्षात् अपच्छेदकः वर्तते अपकारी वर्तते अपि च गाम्भीर्यादिगुणैः विपुलमपि जगत् भवान् मानहीनं करोति भवद्गुणैः सकलमपि जगत्
मानहीनम् अनुभवति आत्मानम् अपि च शत्रुस्त्री निचयेन कीर्तिममलां यः पुष्कले नेहते। पुष्कलेन शत्रुस्त्री निचयेन, पुष्कलेन इति तृतीयान्तं विशेषणं निचयस्य। शत्रुस्त्री निचयेन, शत्रोः या स्त्री तस्याः यः निचयः समूहः तेन पुष्कलेन अतिशोभनेन शत्रुसम्पत्तिसमूहेन यः अमलां कीर्तिम् ईहते तादृशः भवान्। यं जयति भवान् तस्य स्त्रियः निचयेन भवान् अमलां कीर्तिम् ईहते। या एतावन्तः गुणाः भवति सन्ति तथापि गुणसम्पत्ति सत्यामपि का भीतिः या भवन्तं बाधते। अत्र रिस्क नहीं पुष्कलेन इत्यत्र लेने का इति चत्वारि पदानि निहितानि वर्तन्ते। पद्यान्तरम् अस्तु। अन्तिमं पद्यं यथा योगिता अवोचत् यत् कभी खुशी कभी गम इत्यस्मिन् दत्तपद्यां महान् क्लेशः कवीनाम् आसीत्। संयोजकाः कृपया तत्र अवधानं यच्छन्तु। यदि अग्रिमकाले एवं भूताः तत्र दत्तपदी समस्याः न दातव्याः, यतोहि तावान् शब्दः एव नान्विष्यते। अतः मया तु तत्र पद्यं कृतमेव न, तथापि अस्यामेव दत्तपदी समस्यायां प्रेमात्मकं किञ्चित् चित्रं मया भित्तीकृतं वर्तते। नूनं हरिस्कन्दति मे पुरस्तात्। कश्चित् भक्तः कथयति भगवन्तं कृष्णं। नूनं हरिस्कन्दति मे पुरस्तात् भावान् हीनान् सरसीकरोति। हा निर्बले नेह तथापि दृष्टिः काते कृपेत्थं मय्यावरुद्धा। हे हरिः, अहं जानामि यद् भवान् मे पुरस्तात्, मे पुरतः नूनं भवान् स्कन्दति। स्कन्दरगति शोषणयोः इति धातुरस्ति, तत्र गत्यर्थे अत्र प्रयुक्तः वर्तते असौ धातुः। नूनं हरिस्कन्दति मे पुरस्तात्, इदं मम निश्चयः यत् भगवान् कृष्णः मम पुरतः नूनं स्कन्दति। अत्र रिस्क इति पदं नूनं रिस्क इति पदं प्रथमायां पङ्क्तौ आगतं। पुनः भावान् हीनान् सरसीकरोति। मत्स्थान् मम हृदिस्थान् अखिलानपि भावान्, अहीनान् भावान्, समग्रान् भावान्, हीनं तुच्छम्, अहीनं समग्रं, पूर्णं भावं, पूर्णान् अपि भावान् भवान् सरसीकरोति। इदमपि भवतः उपस्थितेः एकं प्रमाणं यत् भवान् इतस्ततः एव अस्ति। परं हा निर्बले, हा इति खेदार्थकम् अव्ययपदं। हा निर्बले नेह, निर्बले मयि इह न तथापि दृष्टिः, तथापि ते दृष्टिः मयि निर्बले नास्ति। अतः का ते कृपेत्थं मय्यावरुद्धा। हे भगवान्, भवान् पुरतः मे तिष्ठति, अपि च भावान् अपि मत्स्थान् सरसीकरोति, तथापि केयं ते कृपा या मयि अवरुद्धा वर्तते इति कश्चन भक्तः स्वकीयां रतिं तत्र अभिव्यङ्क्ते भगवन्तं कृष्णं प्रति। धन्यवादाः सर्वेभ्यः कविप्रमुखेभ्यः। अभिषेक महोदयाय अपि धन्यवादाः। बहूनि उत्तमानि पद्यानि महोदयेन प्रस्तुतानि। अधुना अहं सूर्यहेब्बार महोदयं प्रार्थये यत् स्वीयानि पद्यानि अत्र पद्यानां प्रस्तुतीकरणं करोतु। अनेनैव महोदयेन दत्तपदी इत्यस्य परिचयोऽपि पूर्वं प्रदत्तः। सः अधुना स्वीयानि पद्यानि प्रस्तुतीकरोति। स्वागतम्। धन्यवादाः विघ्नेश महोदयाः। अत्र दत्तपदी इति विषयः मया पूर्वम् उक्तः आसीत्, अतः अग्रे
मम विषयं प्रति प्रविशामि। अत्र आयोजकैः शब्दाः विषयश्च सूचितः, छन्दः तु न सूचितम् इति कारणतः अहम् अनुष्टुप् छन्दसा श्लोकत्रयं विभिन्न छन्दोभिः श्लोकत्रयं च रचितवान् अस्मि। तदिदानीं प्रस्तौमि। नगरम् इति विषये येह मर्त्यादि सन्धात्री शुद्धा शुद्ध गुणैर्युता नगरी बहुविस्तीर्ण स्थाना हैरंब कुक्षिवत् इति। मर्त्यादि सन्धात्री मनुष्यादीन् पाति अथवा धरति इत्यर्थे। शुद्धा शुद्ध गुणैर्युता उत्तम गुणाः अपि सन्ति अनुत्तम गुणाः अपि सन्ति नगर्याम्, अतः शुद्धा शुद्ध गुणैर्युता। नगरी सा बहुविस्तीर्ण स्थाना, बहुविस्तीर्णा भवति नगरी। कथं? हैरंब कुक्षिवत्। हैरंबः इत्युक्ते गणेशः। चम्पूरामायणे वयं पश्यामः हैरंब मंबुरुह डंबर चौर्यनिघ्नम् इति। तद्वत् हैरंब इति गणेशस्य कुक्षिः, उदरं यथा बृहत् भवति तद्वत् नगरी अपि बृहत् वर्तते इत्यस्मिन् अर्थे इदं पद्यं विरचितम्। अग्रे भयम् इति विषयः। कस्यचन बालकस्य भयम् अत्र विवृतम्। स्तोकभीर्बालकः पश्येत् आकुशीर्णाम्बरं पुरः काकभीकर चीत्कारकारी सन् गमनोत्सुकः। तस्य स्थितिः कीदृशी स्यात् इति। स्तोकभी, स्तोक इत्युक्ते अल्पम्, अल्पात् एव या बिभेति सः बालकः आकुशीर्णाम्बरम्, आकुना मूषकेन शीर्णम् अम्बरं कर्तितं किमपि वस्त्रं यदि पश्यति, आकुशीर्णम् अम्बरं यदि पश्यति तर्हि तस्य आकुशीर्ण अम्बरं यदि पश्यति तर्हि काकभीकर चीत्कारकारी, काकः यथा भीकरं रवं करोति तद्वत् भीकरं रवं कुर्वन् गमनोत्सुकः सः स्यात्, सः गमनोत्सुकः स्यात् इति एतस्य पद्यस्य अर्थः। अग्रिमं तृतीयः विषयः आसीत् प्रेम इति। प्रेम इत्यस्मिन् विषये एतत् पद्यं रचितं। भूरिस्कन्दावलम्बश्च स्वनहीन स्मितानि च कालेनेके कथालापाः कान्तायाः प्रेमसूचकाः इति। भूरिस्कन्धावलम्बः, एतत् प्रेयसी प्रियकरस्य स्कन्धे भूरि अवलम्बते, स्कन्धे शेते इति। एवं स्वनहीन स्मितानि च, स्वन नाम शब्दः, शब्दं विना हसन्ती भवति प्रेयसी। पुनः काले अनेके कथालापाः, अनेकान् कथालापान् प्रेयसी करोति। कान्तायाः प्रेमसूचकाः एते गुणाः, एते सर्वेपि कान्तायाः प्रेमसूचकाः भवन्ति इति। एवं प्रेम इति विषयं स्वीकृत्य शब्दाः अपि तत्रैव दर्शिताः, पुनः व्याख्यानं तस्य न क्रियते। पुनः वृत्तान्तरे हम शुद्ध गरीब है इति पदं स्वीकृत्य नगरवर्णनम्। अत्र वसन्ततिलका छन्दसि अस्ति। या वृत्तिदाहमकरोत् क्षमितं जनानां तेषां कुकृत्य सहनोज्झित शुद्धवेषा सा भाति भव्य नगरी बहुधाश्रितानां सौख्यावहैव जननीव विमुक्त सौख्या इति। नगरी जनानां वृत्तिदाहं शमयति। अस्मासु अपि बहवः वृत्ति इति कारणं स्वीकृत्य नगरम् आगताः। तेषां वृत्तिदाहं शमयित्वा ये तत्र वसन्ति तेषामेव कुकृत्य सहनात् शुद्धवेषं त्यक्त्वा अशुद्धा भवति नगरी। अतः तेषां कुकृत्य सहनोज्झित शुद्धवेषा, उज्झितः शुद्धवेषः यया सा उज्झित शुद्धवेषा कुकृत्य सहन कारणतः इति। सा भाति भव्य नगरी, या कापि नगरी भवतु भव्य नगरी भाति आश्रिता सौख्यावहा एव। ये आश्रिताः भवन्ति तेषां सौख्यमेव ददाति, कष्टं कदापि न ददाति। कथं? जननीव, यथा माता अस्ति सा स्वयं कष्टम् ऊढ्वा पुत्राय सौख्यं ददाति, तद्वत् नगरी अपि आश्रितानां कृते सुखं दत्वा स्वयं कष्टानि सहते इत्यस्मिन् विषये एतद्। आर्या छन्दसि कश्चन प्रयासः कृतः। शुकभीरिह दयिते मे रहसीरितमाखु शीघ्रमेष गुरुषु स्वकभीषणवाण्योच्चैः
वदतीतो गमनमेव साधु इति। एतदपि भयम् इत्यस्मिन् विषये एतस्य प्रियकरस्य भयं, प्रिया अपि अस्ति एषः अपि अस्ति, एकान्ते स्तः, परन्तु तत्र कश्चन शुकः अपि अस्ति, अतः सः शुकात् बिभेति। शुकभीः इह दीयते मे, इह शुकभीतिः अस्ति। किमर्थं? रहसि ईरितम्, एकान्ते उक्तं सर्वम्, आशु शीघ्रम् एष गुरुषु। आखु शीघ्रम्, आखु इत्युक्ते मूषकः, मूषकः यथा शीघ्रं धावति तथा एषः अपि शीघ्रं गत्वा गुरुषु सर्वं कथयति। यतोहि शुकः यद् वदति, यद् वयं वदामः तत् पुनः कथयति, अतः मम भीतिः इति। तत्र आखु शीघ्रम् इत्युक्ते आखुः इव शीघ्रम् इति उपमान पूर्वपद समासः कृतः, कथञ्चित् सः सह्यः, यतोहि खुशी इति पदम् आनेतव्यम्। अतः स्वकभीषणवाण्योच्चैः, स्वकभीषणवाण्या, भीषणवाण्या उच्चैः गुरुजनेषु यद् रहसि आवाभ्यां सम्भाषितमासीत् तद् गत्वा वदति इति। एषा कल्पना वस्तुतः मम न, अमरुशतके एतत् पद्यमस्ति। दम्पत्योर्निशिजल्पितं गृहशुकेन आकर्णितं यद्वचः तत्प्रातर्गुरुसन्निधौ निगततस्तस्योपहारं वधूः कर्णालङ्कृति पद्मरागशकलं विन्यस्य चञ्चूपुटे व्रीडार्ता प्रकरोति दाडिमफल व्याजेन वाग्बन्धनम् इति अमरुशतके अस्ति। तत् पद्यं तत्र अस्ति इति कृत्वा तत्रैव अस्य अर्थः अपि द्रष्टव्यः, मया पुनः न उच्यते। प्रेम विषये ब्रूतो हारि स्कन्दवाहस्य शोभा त्वय्यस्तीति प्रेमिणौ मानहीनौ। ब्रूतः इति ब्रवीति, ब्रूतः इति द्विवचनं। प्रेयसीं प्रियकरः वदति, प्रियकरः प्रेयसीं वदति। हारिस्कन्दवाहस्य शोभां, स्कन्दवाहस्य शोभा त्वयि हारि अस्ति। हारि इति अत्र क्रियाविशेषणरूपेण स्वीकरणीयं, नो चेत् शोभा इत्यत्र हारिणी इति वक्तव्यं भवति। हारि शोभा अस्ति इति। स्कन्दवाह, स्कन्दः इत्युक्ते षण्मुखः, षण्मुखस्य वाहनं मयूरः, अतः मयूरस्य शोभा त्वयि अस्ति इति मानहीनौ ब्रूतः। मानम् इत्युक्ते प्रणयकोपः मानम् इत्युच्यते, युद्धे कोपः चेत् मन्युः इत्युच्यते। अत्र मानहीनौ, यदा प्रणयकोपः न भवति तदानीम् एवं कथयतः, मयूरस्य शोभा इव तव शोभा अस्ति इति। प्रेयसी प्रियकरं, प्रियकरः प्रेयसीं। माने काले नेतितौ युध्यमानौ, माने काले यदा कोपः भवति तदानीं न इति युध्यमानौ। तुल्यः काकेन इति च ब्रूतः इति, काकेन तुल्यः इति ब्रूतः। एवं प्रेम चित्रं, प्रेम इति विचित्रं भवति इत्यर्थे एषा दत्तपदी मया पूर्णा। एवं अत्र अवसरं कल्पितवद्भ्यः च वैतुहि गणाध्यक्षेभ्यः विघ्नेश प्रभृतिभ्यः धन्यवादान् समर्प्य विरमामि। धन्यवादाः। अतीव चित्तचोरकाणि पद्यानि तत्र प्रस्तुतीकृतानि सूर्यहेब्बार महोदयेन, तेषां कृते धन्यवादाः। पुनः योगिता महोदयायाः अभिषेकवर्यस्य च ताभ्याम् उक्तं यत् अस्माभिः कठिनानि हिन्दीपदानि दत्तानि, कभी खुशी कभी गम इत्यत्र। तस्य दोषस्य परिहारः एवं कृतः यत् अस्माभिः वृत्तम् अदत्तं, वृत्तं स्वेच्छया स्थापितं, तर्हि तस्य परिहारत्वेन तथा कृतः इति चिन्तयन्तु। पुनः क्षमामपि याचामहे। एवं नैव नैव दोषाय इति सर्वथा नोक्तं। तर्हि अतीव सम्यगेव पद्यानां योजनं सम्यगेव आसीत्। हरि ओम्। हरि ओम्। आम् सत्यम्। अस्तु, अस्माकं चत्वारः कवयः पुनः नामानि वदामि। वाराणसीतः गोविन्दपौडेलवर्याः, पुनः गोवातः योगितावर्या, पुनः जयपुरतः अभिषेकशर्मवर्यः, पुनः कर्णाटकतः सूर्यहेब्बारवर्याः। एतैः अतीव सरलानि तथा सरसानि च पद्यानि प्रस्तुतानि। सर्वैः मह्यं तु बहु अरोचत।
पुनः ये ये प्रेक्षकाः पश्यन्ति तेषामपि एतानि पद्यानि रोचिष्यते इति अस्माकं विश्वासः वर्तते। तर्हि एतेभ्यः कविभ्यः चवैतुहि इत्यस्य पक्षतः अहं भूयः भूयः धन्यवादान् समर्पयामि। भवद्भिः अतीव रम्यानि पद्यानि अत्र आगत्य प्रस्तुतानि। पुनः एतस्य सत्रस्य कृते महान् कालः दत्तः, प्रायः 1 घण्टातः अधिकः कालः अत्र यापितः। तत्कृते अपि भवद्भ्यः सर्वेभ्यः धन्यवादान् यच्छामि। पुनः ये प्रेक्षकाः शुश्रूषवः सन्ति तेषां कृते अपि चवैतुहि इत्यस्य पक्षतः मया धन्यवादाः समर्प्यन्ते। एवं शान्तिपाठं कृत्वा कार्यक्रमस्यास्य समापनं कुर्मः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखमाप्नुयात्।